കഥ എന്താ നിങ്ങൾക്ക് സബ് ജില്ലയിലൊക്കെ പോകാൻ പറ്റുന്ന ഒരു കഥയാണ്. അതുകൊണ്ട് നിങ്ങൾ ഒന്ന് ഇത് മുഴുവൻ കാണണം. ഞാൻ പറയുന്നത് മുഴുവൻ കേൾക്കണം. ആദരണീയः विद्याकर्तारः आगतवन्तः अध्यापकः प्रिय छात्राः सर्वेभ्यः मम विनीतप्रणामः। एकः काकः अस्ति। तदा ग्रीष्मकालः। काकस्य पिपासा जलम् आवश्यकम्। अत्र पश्यति जलं नास्ति, तत्र पश्यति जलं नास्ति, कुत्रापि जलं नास्ति। काकः कष्टेन बहुदूरं गच्छति। सः एकं घटं पश्यति। काकः अतीव सन्तोषः भवति, किन्तु घटे स्वल्पमेव जलम् अस्ति। किं करोति, जलं कथं पिबामि इति काकः चिन्तयति। काकः चात्मीयः। सः एकम् उपायं करोति। शिलाखण्डम् आनयति, घटे स्थापयति, पुनः गच्छति, पुनः शिलाखण्डम् आनयति, पुनः घटे स्थापयति। जलम् उपरि उपरि आगच्छति। सन्तोषेण जलं पिबति, अन्यत्र गच्छति।